आश्रय नाही भूतली, तुझ वाचून आश्रय नाही भूतली। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। ओम श्री महागणाधिपति देवताभ्यो नमः। श्रीमात्रे नमः। देवाय नमः। लक्ष्मीदेव श्री महाविष्णु ब्रह्म विष्णु महेश स्वरूप श्री दत्तात्रेयाय नमः। श्री दत्ता शरण मम। श्री पांडुरंगाय नमः। श्री पांडुरंगाय शरण मम। ओम नमो नारायणाय नमो भगवते वासुदेवाय नमः। गोविंदाय नमः। अनंत पद्मनाभेश्वराय नमः। अच्युताय नमः। पद्मनाभामोदयाय माधवाक्षधन्वंत स्वरूपाय नमः। ओम गं गणपतये नमः। ओम श्री महालक्ष्मीदेवी नमः। ओम ऐं सरस्वत्यै नमः। श्री ओम दुम दुर्गायै नमः। ओम सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। शुभोदयम। अभिषेक स्नानं। ओम नानाविध परमलपत्र पुष्पाभिषेकं क्षीराभिषेक स्नानं समर्पयामि। पंचामृताभिषेक स्नानं समर्पयामि। हरे गंगे हरे गंगे हरे गंगे गंगा जलाभिषेक नानाविध परमलपत्र पुष्पाभिषेक स्नानं समर्थ सद्गुरु साईनाथ। ओम श्री खाटू बाबा की जय। ओम श्री समर्थ सद्गुरु साई बाबा की जय। हर हर महादेव शंभो शंकर नमः। श्री विश्वावसनाम संवत्सरे श्री विश्वावसनाम संवत्सरे उत्तरायणे श्री विश्वावसनाम संवत्सरे उत्तरायणे श्रीश्वरतो ज्येष्ठमासे शुक्लपक्षे शुभवासरे हिंदुवासरे सोमवासरे महादेवार शिववार शुभवार शुभनक्षत्र शुभतिथौ प्रातःकालः समर्थ सद्गुरु श्री शिरडी साईनाथ महाराज की शुभोदयम। जय बोलो साई बाबा की जय। शिरडी वाले महाराज की जय। दत्तात्रेय भगवान की जय। ओम साई श्री साई जय जय साई। ओम साई श्री साई जय जय साई। ओम श्री गुरु ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। ओम श्री गुरु ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री साईनाथ गुरुवे सर्वलोकानां विषये गौरवज्ञाननिधये सर्वविद्यानां श्री मेघ दक्षिणामूर्तये नमो नमः। श्री साई बाबा की जय। गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। तस्मै श्री गुरुवे नमः। तस्मै श्री गुरुवे नमः। जग में सुंदर है दो नाम, चाहे कृष्ण कहो या राम। बोलो राम राम राम, बोलो राम श्याम श्याम। बोलो राम राम राम, बोलो श्याम श्याम श्याम। ब्रिज में एक चुरावे, एक बेर बिननी संग खावे। माखन ब्रिज में एक चुरावे, एक बेर बिननी संग खावे। प्रेम भाव से भरे अनोखा राम बोलो। श्याम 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 बोलो राम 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 बोलो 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 श्याम श्याम श्याम। राम चरण सुखदाई भज मन साई चरण सुखदाई भज मन राम चरण सुखदाई। जय चरणन से निकस सुरसारी शंकर जटा समाये जटा शंकर नाम पड़ो है त्रिभुवन कारण आय भज मन राम चरण सुखदाई। जय चरणन की चरण पादुका भरत मन लाई कोई चरण देवत धोई लीनो राघव राजा राम पतित पावन साई रघुपति राघव राजा राम पतित पावन पतित पावन साई पतित पावन साई पतित पावन साई पतित पावन साई रघुपति राघव राजा राम पतित पावन पतित पावन साई पतित पावन साई। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय।